वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते हार्दं स्वागतं व्याहरामि। अधुना लघुशब्देन्दुशेखरस्य कारकप्रकरणम् आधृत्य विचारः प्रचलिष्यति। अत्र सूत्रं भवति कर्तुरीप्सिततमं कर्म। एतत् सूत्रं समाश्रित्य व्याख्यानं भवति। अत्र व्याख्यानस्य मुख्याः अंशाः भवन्ति। सूत्रार्थः, फलस्यापि कर्मत्वसाधनं, सूत्रे कर्तृपद उपादानस्य प्रयोजनं, सूत्रे तमपग्रहणस्य फलम्, एवं च कर्तुरीप्सिततमं कर्म इति सूत्रे कर्मग्रहणस्य प्रयोजनम् इत्यादयः विषयाः चर्चिताः भविष्यन्ति। कर्तुरीप्सिततमं कर्म इति सूत्रं वर्तते। कारकप्रकरणे इदं सूत्रम् अस्ति। कारकशब्दः यौगिकः क्रियापरः वा इति पूर्वम् अस्माभिः आलोचितं। करोति इति कारकं क्रुधातोः कर्तरी अर्थे नवल प्रत्यये कारकशब्दः निष्पन्नः भवति। करोति क्रियां सम्पादयति, निष्पादयति इति कारकम्, अर्थात अथवा कर्तृकर्मादि व्यपदेशान् करोति इति कारकम् इति व्युत्पत्त्या कारकशब्दः यौगिकः क्रियापरः इति विषये अस्माभिः पूर्वम् आलोचितम्। कारकशब्दः योगरूढ़ोऽपि वर्तते। तेन कर्त्रादि षड्बोधकः कारकशब्दः इति निष्पद्यते। षट् कारकाणि सन्ति। तज्जथा कर्ता, कर्म, करण, संप्रदान, अपादानम्, अधिकरणम्। तत्र एकमेव कारकम् अस्ति। एकस्य अखण्डस्य कारकस्य कथं षड्भेदाः सन्ति इत्यस्मिन् विषये यदि विचारः क्रियेत तर्हि एकस्य अखण्डस्य कारकस्य फलसिद्धौ क्रियासिद्धौ कारणभेदात् शक्तिभेदोऽपि वर्तते। अतएव भर्तृहरिणा उक्तं निमित्तभेदात् एकैव भिन्नः शक्तिः प्रतीयते सोढाकर्तृत्वमेवाहुः तत्प्रवृत्ति निबन्धनम् इति। भवन्तः जानन्ति सूत्रं षड्विधं भवति। संज्ञा, परिभाषा, विधिः, नियमः, अतिदेशः, अधिकारश्च। एषु षड्विधेषु सूत्रेषु कर्तुरीप्सिततमं कर्म इति सूत्रं संज्ञासूत्रम्,
अनेन सूत्रेण कर्म संज्ञा विधीयते। अत्र सूत्रे त्रीणि पदानि सन्ति। कर्तुः इति षष्ट्यन्तं पदम्, ईप्सिततमम् इति प्रथमान्तं पदम्, कर्म इति प्रथमान्तं पदम्। कारके इति अधिकारसूत्रस्य अत्र सूत्रे उपस्थितिः भवति। अधिकारः नाम उत्तरोत्तरगमनम् अथवा योगे योगे उपतिष्ठते। कारकाधिकारे कर्तुरीप्सिततमं कर्म इति सूत्रं पठ्यते। अतएव कारके इति सूत्रस्य अत्र उपस्थितिः भवति। कारके इति सप्तम्यन्तं पदमस्ति, किन्तु तत्र विपरिणामः भवति। सप्तम्यन्तं विपरिणम्य प्रथमान्तं जातम्, अर्थात कारकम् इति। अतएव यदा अस्य सूत्रस्य उपस्थितिः भवति, कारके इत्यस्य स्थाने कारकम् इति प्रथमान्तं पदम् उपतिष्ठते। अतएव कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात् इति सूत्रार्थः निष्पन्नः। कर्तुः ईप्सिततमं भवति संज्ञे, कर्म भवति संज्ञा। कर्तुः ईप्सिततमम् उद्दिश्य कर्म संज्ञा विधीयते। अतएव अत्र संज्ञा संज्ञी भावोपि निरूपितः भवति। एवं च अत्र सूत्रे यः ईप्सित शब्दः वर्तते, सः ईप्सित शब्दः यौगिकः अर्थात क्रियापरः। आप्तुं संबन्धुम् इच्छति इति विग्रहे आप्लुव्याप्तौ इति धातोः सन् प्रत्यये मतिबुद्धि पूजार्थेभ्यश्च इति सूत्रेण कर्मणि वर्तमाने च अर्थे उत्कप्रत्यये ईप्सित इति पदं निष्पद्यते। मतिबुद्धि पूजार्थेभ्यश्च इति सूत्रेण कथम अक्तप्रत्यय भवति इति जिज्ञासा उदेति। यतो हि अनेन सूत्रेण मत्यर्थकेभ्यः धातुभ्यः, बुद्ध्यर्थकेभ्यः धातुभ्यः, पूजार्थकेभ्यः धातुभ्यः एव उत्कप्रत्ययः विधीयते। आप्लुव्याप्तौ इति धातुः न मत्यर्थकः, नापि बुद्ध्यर्थकः, नापि पूजार्थकः। अत्र कथं मतिबुद्धि पूजार्थेभ्यश्च इति सूत्रेण अक्तप्रत्ययः संजातः इति जिज्ञासा उदेति। वस्तुतः मतिबुद्धि इति सूत्रे मति शब्दस्य अर्थः भवति इच्छा। यतो हि अत्र सूत्रे बुद्धि शब्दस्य पृथक् ग्रहणं कृतं पाणिनिना। अतएव मति शब्देन इच्छा अर्थः गृह्यते। एवं च इच्छार्थे सन् प्रत्यय भवति, अतएव न कश्चन दोषः। ततः अतिशयेन ईप्सितम् इति विग्रहे अतिसायने तमपिष्ठनौ इति सूत्रेण तमप्रत्यये ईप्सिततमम् इति पदं निष्पन्नं भवति। एवं च संबंधार्थकात् आपधातोः सन् प्रत्यये निष्पन्नतया संबंध इच्छा विषयपरः ईप्सित शब्दः तस्य संबंधुम् इष्यमाणम् इत्यर्थः। अभीष्टार्थे ईप्सित शब्दः न रूढ़ः
किन्तु यौगिकः अथवा क्रियापरः इति नागेशेन प्रतिपादितम्। कर्तुरीप्सिततमं कर्म इति सूत्रे कर्तुः इति षष्ट्यन्तं पदं वर्तते। तस्य पदस्य कः अर्थः इत्यस्मिन् विचारे नागेशः कथयति कर्तुः इति षष्ट्यन्तं पदम् अक्तस्य च वर्तमाने इति सूत्रेण कर्तरि अर्थे षष्ठी विभक्तिः विधीयते। कर्तुः इत्यत्र प्रकृत्यर्थः कर्ता, ङस् विभक्तेः अर्थः कर्ता, यतो हि कर्तृशब्दात् षष्ठी विभक्तौ एकवचने ङस् प्रत्ययः भवति। अतएव कर्तृशब्दस्य अर्थः कर्ता, ङस् विभक्तेः षष्ठी विभक्तेः अपि अर्थः भवति कर्ता, यतो हि कर्तरि अर्थे षष्ठी विभक्तिः विधीयते। अत्र प्रकृत्यर्थः कर्तुः प्रत्ययार्थकर्तरि कथम अभेदान्वयो भवति इति प्रश्नः उदेति। यथा घटो घटः इत्यत्र अभेदान्वयो न भवति तथा अत्रापि अभेदान्वयः न संभवति इति शंका जागर्ति। यतो हि विशेष्यवाचक पदस्य यह धर्मः स एव धर्मः यदि विशेषणवाचक पदस्य तर्हि अभेदान्वयः न भवति। यथा घटो घटः इत्यत्र विशेष्यवाचक पदस्य घटस्य धर्मः भवति घटत्वम्, विशेषणवाचक पदस्य घटस्य धर्मः भवति घटत्वम्। अतएव उभयोः विशेष्य विशेषणवाचक पदयोः धर्मः एकः एव। अतएव यथा तत्र भेदान्वयः न भवति तथा कर्तुः इत्यत्र प्रकृत्यर्थः कर्ता प्रत्ययार्थः कर्ता उभयोः धर्मः एकः एव। तर्हि अत्र कथम अभेदान्वयः जातः इति प्रश्नस्य आशयः। वस्तुतः अत्र तद्धर्मभेदस्य सत्वात् अभेदान्वयो भवत्येव, यतो हि अनन्यलभ्यो हि शब्दार्थः इति न्यायेन कर्तृषष्ट्याः आश्रयमात्रम् अर्थः प्रकृत्यर्थकर्तृः व्यापाराश्रयः अर्थः। यतो हि धातोः अर्थद्वयम् अस्ति, व्यापारः फलं च, व्यापाराश्रयः कर्ता फलाश्रयः कर्म। अतएव प्रकृत्यर्थः यः कर्ता तस्य अर्थः भवति व्यापाराश्रयः। एवं च ङस् प्रत्ययस्य अर्थः भवति कर्ता, तस्य अर्थः भवति आश्रयः। अतएव उद्देश्यभूतस्य प्रत्ययार्थस्य आश्रयो अर्थः, विधेयरूपस्य प्रकृत्यर्थस्य व्यापाराश्रयो अर्थः। अतएव तत्र उभयोः धर्मभेदात् अभेदान्वयो भवत्येव। यथा नीलघटः घटः इत्यत्र अभेदान्वयः संभवति, तथैव अत्रापि विधेयांशेपि अधिक अवगाहि शब्दबोधस्थले तन्नियमः न स्वीक्रियते। अथवा अत्र सूत्रे कर्तृपदस्य स्वतन्त्राभिन्नः यः कर्ता इत्येवं शब्दबोध स्वीकारे न कश्चन दोषः आपतति, नूनम् अभेदान्वयः संभवति एव। अत्र आपधात्वर्थः संबंधः, सन प्रत्ययस्य अर्थः इच्छा, तम प्रत्ययस्य अर्थः प्रकर्षः, क प्रत्ययस्य अर्थः आश्रयः।
एवं च केन आप्तुम इति आकांक्षाया प्रकृत धातु उपात्त व्यापारेण इति अर्थात् लभ्यते। तेन कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रय कर्म इति अर्थः संपन्नः। यथा रामः तण्डुलं पचति। अत्र वाक्ये तण्डुलं भवति कर्मपदम्, रामः भवति कर्तृपदम्। कर्तृवृत्ति व्यापारः अर्थात रामवृत्ति व्यापारः विक्लित अनुकूलः व्यापारः। तत्प्रयोज्य फलं विक्लिति, विक्लित्याश्रयः तण्डुलः। अतः तण्डुलस्य कर्मत्वं सिद्ध्यति। इतः पूर्वम् अस्माभिः आलोचितं यत् इप्सित इत्यत्र मतिबुद्धि पूजार्थेभ्यश्च इति सूत्रेण अत्क प्रत्ययः भवति। कस्मिन् अर्थे? वर्तमाने अर्थे अक्त प्रत्ययो विधीयते, परन्तु अत्र वर्तमानकालः न विवक्षितः। तेन कटं कृतवान् इति भूतकाले, कटं करिष्यति इत्यत्र भविष्यत्कालेपि कर्मत्वं सिद्ध्यति। यदि अत्र वर्तमानकालः विवक्षितः स्यात् तर्हि केवलं कटं करोति इत्यत्र एव कर्मसंज्ञा स्यात्। एवं भूतकाले कटं कृतवान्, भविष्यत्काले कटं करिष्यति, एतादृशाः प्रयोगाः न सिद्ध्यन्ति। भवन्तः जानन्ति धातोः अर्थद्वयं वर्तते, व्यापारः फलं च। व्यापाराश्रयः कर्ता, फलाश्रयः कर्म। अत्र प्रश्नः आगच्छति, फलस्य कर्मत्वम् अस्ति न वा? स्तूकं पचति इति वाक्ये स्तूकं भवति कर्म, किन्तु स्तूकं न फलाश्रयः, स्तूकं तु फलम्। अत्र कथं फल कर्मत्व सिद्धिर्भवति? एतस्मिन् विषये नागेशः विचारम् उपस्थापयति। फलस्यापि फलसंबंधित्वात् अर्थात् फलाश्रयत्वात् कर्मत्वं साधयति नागेशः। अतः स्तूकं पचति इत्यत्र स्तूकं भवति फलं, तस्य व्यपदेशिवत् भावेन फलाश्रयत्वं स्वीकृत्य कर्मत्वं संसाधितं तेन। केषांचित् मते पचति इत्यत्र पाकं करोति इति विवरणं भवति। पच धातोः विक्लिति उत्पत्ति अनुकूल व्यापारो अर्थः वर्तते। अतः उत्पत्ति रूप फलाश्रयत्वेन विक्लितेः फलाख्यकर्मत्वं सिद्ध्यति। विक्लित्यादि रूप फलाश्रयतया तण्डुलादेः कर्मत्वं सिद्धं। तेन स्तूकं पचति इति कर्मत्वं निष्पन्नम्। अपरेषां केषांचित् विदुषां मते क्रियाविशेषणानां कर्मत्वं क्लीबत्वम् एकत्वम् इति वचनात् एव स्तूकं पचति इत्यादौ कर्मत्व सिद्धि भवति। अत्र सूत्रे अर्थात कर्तुः ईप्सिततमं कर्म इति सूत्रे कर्तृपद उपादानस्य
किं प्रयोजनम् एतस्मिन् विषये सिद्धान्तकौमुद्यां लघुशब्देन्दुशेखरे च विचारः प्रचलितः। कर्तुः किं मासेषु अश्वं बध्नाति इति पंक्तिः सिद्धान्तकौमुद्यां वृत्तौ वर्तते। अस्य अयमाशयः यत् सूत्रे कर्तुः इति पदस्य अभावेपि केन अप्तुम् इति जिज्ञासायां कारकाधिकारेण व्यापारस्य क्रियायाः लाभो भवति। अर्थात् अत्र कारके सूत्रस्य अधिकारो वर्तते। तेन अधिकारेण कारके विद्यमाना या क्रिया तया क्रियया उत्पन्नं यत् फलं तस्य फलस्य आश्रयः अर्थात् आधाररूपेण कामनायाः इष्टविषयः कर्म इत्यर्थकरणेन कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रय उद्देश्यं कर्म इत्यनेन सकल इष्टसिद्धि भवति। अतः कर्तुरीप्सिततमं कर्म इति सूत्रे कर्तृग्रहणं व्यर्थम् इति मनसि निधाय कर्तुः किम् इति प्रश्नः समुपस्थापितः। अस्य प्रश्नस्य समाधानाय उत्तरं प्रस्तौति लिखितः सिद्धान्तकौमुद्यां मासेषु अश्वं बध्नाति इति। अर्थात् मासशब्दस्य कर्मसंज्ञावारणाय सूत्रे कर्तृपदग्रहणम् आवश्यकम्। मासक्षेत्रे मासभक्षणाय प्रवृत्तम् अश्वं मासनाशो यथा न स्यात् तदर्थम् अन्यत्र बध्नाति इति अर्थः। यदि सूत्रे कर्तृग्रहणं न क्रियेत तर्हि व्यापार प्रयोज्य फलाश्रयः कर्म इत्यर्थः भविष्यति। व्यापारोऽयं कर्तृनिष्ठः कर्मनिष्ठो वा इति नियमो नास्ति। अतः कर्मनिष्ठ व्यापारजन्य फलाश्रयस्यापि कर्मसंज्ञा प्राप्नोति। तेन मासेषु अश्वं बध्नाति इत्यत्र अश्व भवति कर्म एवं च मासा मे गलबिलाधः संयोगाश्रयाः भवन्तु इति भक्षण क्रियाकर्तुः अश्वस्य इच्छा। अश्वस्य भक्षण रूपा या क्रिया सापि कारकवृत्ति व्यापार अस्ति। सा च भक्षणानुकूला क्रिया तस्याः गलविलाधः संयोगः फलं तस्याश्रयः मास। अतः मासस्य कर्मसंज्ञा प्राप्नोति। तेन मासेषु अश्वं बध्नाति इत्यस्य स्थाने मासान् अश्वं बध्नाति इति प्रयोगः स्यात्। अत्र अनिष्टापत्तिवारणाय सूत्रे कर्तृग्रहणम् आवश्यकम्। कृतेषु कर्तृग्रहणे कर्तरि क्षेत्रस्वामिने वर्तमाना क्रिया बंधन क्रिया अस्ति न तो भक्षण क्रिया। बंधन फलाश्रयः अश्वः एव न तो मासः। अतएव उच्यते कर्मणः ईप्सिता मासाः न तो कर्तुः इति। कर्तुरीप्सिततमं कर्म इति सूत्रे ईप्सिततमम् इति वर्तते। तत्र ईप्सिततमम् इति पदे तमपग्रहणं कृतं पाणिनिना। तमपग्रहणं किमर्थम् इति प्रश्नः उत्थापितः दीक्षितेन।
तस्य अयमेव आशयः यत् अत्र अवयवद्वारा समुदाय प्रश्नः अर्थात् ईप्सिततमग्रहणं किमर्थम् इति प्रश्नः अर्थात् कर्तुः उद्देश्यं कर्म इत्येव सूत्रमस्तु ईप्सिततमग्रहणं मास्तु इति प्रश्नस्य आशयः। कर्तृवृत्ति इच्छीय उद्देश्यताश्रयः कर्म इति अर्थः संजातः। प्रश्नस्य उत्तरम् अपि लिखितेन सिद्धान्तकौमुद्यां प्रदत्तं पयसा ओदनं भुङ्क्ते इति। ओदनभोजने पयः उद्देश्यत्वात् पयसः कर्मसंज्ञा प्राप्नोति। यतो हि ईप्सिततमग्रहणाभावे यत्किञ्चित् इच्छा उद्देश्यस्य कर्मत्वं प्राप्नोति। कृते तु ईप्सितग्रहणे फलाश्रयत्व प्रकारक इच्छा उद्देश्यस्य एव कर्मसंज्ञा स्यात्। पयसा ओदनं भुङ्क्ते इत्यत्र भोजनक्रियां प्रति अधिक उपकारकत्वेपि भोजने प्राधान्यम् ओदनस्य एव अस्ति। यः ओदनः ईप्सिततमः तस्य ओदनस्य भवति कर्मसंज्ञा न तु पयसः। पयस्तु ओदनस्य सिंचने संस्कारकं भवति, अतएव करणं न तु कर्म। अतः पयसा इत्यत्र करणे तृतीया विधीयते। यदा कृतभोजनपि देवदत्तः पयोलाभलोभेन ओदनभोजने प्रवर्तते तदा इदम् उदाहरणम्। यदा फलाश्रयत्वेन पयसः विवक्षा तदा पयो भुङ्क्ते इति प्रयोगः भवत्येव। एवं च पयसः कर्मसंज्ञा सिद्ध्यति। करणत्वेन विवक्षयां पयसा भुङ्क्ते इति व्यवस्थया प्रयोगद्वयस्य सिद्धिर्भवति। वस्तुतः ईप्सिततमं सूत्रे ईप्सितपदे तमग्रहणस्य किं फलम् इति जिज्ञासायां नागेशः कथयति अग्नेः माणवकं वारयति। ईप्सितशब्दस्य अतिशयार्थे तमप्रत्यये ईप्सिततमम् इति पदं निष्पन्नम्। अत्र तमग्रहणस्य किं प्रयोजनम् इति जिज्ञासायाम् अग्नेः माणवकं वारयति इति उत्तरं प्रदत्तं नागेशेन। यदि सूत्रे तमग्रहणं न क्रियते तर्हि कर्तुरीप्सिततमं कर्म इति सूत्रस्य स्वरूपं स्यात्। अत्र सूत्रे ईप्सितपदं वर्तते। वारणार्थानाम् ईप्सितः इति सूत्रेपि ईप्सितपदं वर्तते। कर्तुः ईप्सितस्य कर्मसंज्ञा स्यात्। एवं च बारिधातुयोगे ईप्सितस्य अपादानसंज्ञा भवति। कर्मसंज्ञासूत्रे तमग्रहणाभावे उभयोः समानविषयत्वम् अस्ति। एवं च अग्नेः माणवकं वारयति इत्यत्र वारणार्थानाम् ईप्सितः इति सूत्रेण माणवकस्य उपादानसंज्ञा प्राप्नोति। एवं च कर्तुरीप्सिततमं कर्म इति सूत्रेण फलाश्रयत्वात् माणवकस्य कर्मसंज्ञा प्राप्नोति। तर्हि अत्र उपादानसंज्ञा स्यात् अथवा कर्मसंज्ञा इति जिज्ञासायां परत्वात् कर्मसंज्ञा स्यात्। यतो हि विप्रतिषेधे परं कार्यम् इति नियमो वर्तते। एवं च अष्टाध्याय्याम् आदौ अपादानसंज्ञा तदनन्तरं कर्मसंज्ञा भवत्। वारणार्थानाम् इति सूत्रं
कर्मसंज्ञायाः अपवादः स्यात्। परात् अपवादः बलीयान् एवं च माणवकस्य कर्मत्वं न स्यात्। माणवकस्य अपदानसंज्ञा स्यात्। निरवकाशविधिः अपवादः इति नियमो वर्तते। परन्तु अग्नौ अपादानसंज्ञायाः अवकाशः अस्ति। अतः कथं कर्मसंज्ञायाः अपवादः अपादानसंज्ञा इति पुनरपि मनसि जिज्ञासा उदेति। अत्र वस्तुतः अग्नेः अपि बारी धातु उपस्थाप्य संयोगरूपफलाश्रयत्वात् अग्निः इत्यत्र कर्मसंज्ञा प्राप्नोति। तथा च अग्निं माणवकं वारयति इति अनिष्टप्रयोगः स्यात्। बारिधातोः व्यापारद्वयं वर्तते। संयोगानुकूलव्यापारः अभावानुकूलव्यापारश्च। अत्र संयोगानुकूलव्यापारः कस्य इति जिज्ञासा माणवकस्य। तद् अभावानुकूलव्यापारः दूरीकरणादिः वृत्त्यस्य। अत्र संयोगः भवति फलम् एवं च संयोगाश्रयः भवति अग्निः। अतः अग्नेः कर्मसंज्ञा प्राप्नोति। संयोगानुकूल व्यापार अभावानुरूप फलाश्रयः माणवकः। तेन माणवकस्य कर्मसंज्ञा प्राप्नोति। सर्वत्र द्रुष् गम पठ इत्यादीनां धातूनां योगे कर्मसंज्ञा भवति। केवलं बारिधातुयोगे अपादानसंज्ञा भवति। अतएव यदि सर्वत्र कर्मसंज्ञा स्यात् तर्हि बारिधातुयोगे अपादानसंज्ञा कुत्र स्यात्? अतः निरवकाशविधित्वात् अपादानं भवति कर्मसंज्ञायाः अपवादः। अपवादत्वात् अग्निः माणवकः उभयत्र अपादानसंज्ञा भविष्यति। एष एव प्रवृत्तिविघातकः। माणवकस्य अग्नौ प्रवृत्तौ बाधो भवति प्रवृत्तिविघातः। कर्तुरीप्सिततमम् इति सूत्रे वारणार्थानाम् इत्यत्र च ईप्सित शब्दः उभयत्र यौगिकः न तु रूढः। संयोगरूपं फलं भृत्यादि व्यापारजन्यं न भवति। वारयतेः कर्ता तु भृत्यः किन्तु तत्कर्म माणवक व्यापारजन्यं संयोगरूपं फलम्। अतः अग्निः इत्यत्र कर्मसंज्ञायाः प्राप्तिरेव नास्ति इति पुनरपि शंका आयाति। अस्याः शंकायाः समाधानार्थं नागेशः कथयति यत् वस्तुतः कर्तृवृत्तिव्यापारवाचकधातुपातफलाश्रयत्वम् इत्यर्थस्य एव स्वीकारे अग्निः इत्यत्र कर्मसंज्ञा भवत्येव। वारयतेः कर्ता भृत्यादि भृत्यनिष्ठ बारिधातुपात संयोगरूप फलाश्रयत्वं कर्मत्वम् इति अर्थः कर्तुः इति सूत्रात् लभ्यते। अग्नेः धातुपात संयोगरूप फलाश्रयत्वात् कर्मत्वं समागतम्। अतः सूत्रे तमग्रहणवशात् एव इष्टसिद्धिर्भवति। एवं च तमग्रहणाभावे माणवकस्य कर्मसंज्ञा न स्यात्। तथा च अग्निं माणवकं वारयति इति अनिष्टापत्तिवारणाय ईप्सितपदे तमग्रहणं कृतं पाणिनिना। एवं च तमग्रहणे तु ईप्सितमात्रे अपादानसंज्ञा प्राप्नोति।
प्रकर्ष विवक्षायाम ईप्सिततमे कर्म संज्ञा प्राप्नोति। इत्थम द्वयोः विषय विभागात् बाध्यबाधक भाव प्रसंगः नास्ति। ईप्सित मात्रे अपादान संज्ञा सावकाशा भवति। अतः परत्वात् ईप्सिततमे कर्म संज्ञा भवति। तेन अग्नेः माणवकं वारयति इत्यत्र माणवकस्य कर्म संज्ञा भवति। एतदेव तमग्रहणस्य प्रयोजनम् इति नागेशेन समाहितम्। तत्र किं तावत् ईप्सिततमत्वम् इति विचारः समागच्छति। अतएव ईप्सिततमपदस्य परिष्कारः नागेशेन विहितः। प्रकृतधात्वर्थ प्रधानीभूत व्यापार प्रयोज्य प्रकृतधात्वर्थ फलाश्रयत्वेन उद्देश्यत्वं कर्मत्वम् अग्नेः माणवकं वारयति इत्यत्र प्रकृतधातुः वारिधातुः वारिधात्वर्थ प्रधानीभूत व्यापारः तत्प्रयोजनं तत्प्रयोज्यं प्रकृतधात्वर्थ फलं वारिधात्वर्थ प्रवृत्ति निवृत्ति रूपं फलं तस्य आश्रयत्वेन उद्देश्यं माणवकः। तेन अग्न्यादौ कर्मसंज्ञा न भवति। यतो हि एतादृशम् ईप्सिततमत्वम् अग्नौ नास्ति। ईप्सिततमत्वलक्षणे फलव्यापारयोः प्रकृतधात्वर्थत्वं सन्निवेशितम्। एतत्तु प्रत्यासक्तिलभ्यम् अर्थात उपस्थितत्वात् लभ्यम् अथवा कर्तृग्रहण सामर्थ्यात् लभ्यम्। जद्धात्वर्थ व्यापारः तद्धात्वर्थ फलमेव स्वीकृतम्। ईप्सिततमत्वलक्षणे प्रकृतधात्वर्थंस निवेशस्य अपरम् अपि एकं प्रयोजनम् अस्ति। तज्जथा मासेषु अश्वं बध्नाति इत्यत्र यदा पुष्ट्यर्थं मासभक्षणाय मासक्षेत्रे अश्वस्य बन्धनं भवति तदापि मासाणां कर्मत्वं न प्राप्नोति। यतो हि बन्धनजन्यभक्षणफलाश्रयं मासाणां वर्तते परन्तु भक्षणं न बन्धधात्वर्थः। अत्र प्रकृतधातुः भवति बन्धधातुः। बन्धधात्वर्थ फलाश्रय अश्व एव न तु मासः। अतः मासाणां कर्मसंज्ञा न प्राप्नोति। कर्मलक्षणे प्रयोज्यत्वनिवेशस्य किं फलम् इति प्रश्नः समागच्छति। यतो हि कर्तृवृत्तिव्यापारप्रयोज्य फलाश्रय कर्म इति पूर्वं प्रतिपादितम्। अत्र लक्षणे प्रयोज्यपदनिवेशस्य किं फलम् इति प्रश्नः आयाति। प्रयोज्यं नाम तज्जन्यजन्यं। प्रयोज्यपदस्य स्थाने जन्यमिति कथं नोक्तम् इति आशयः। वस्तुतः गाम्पयोदोग्धि इत्यत्र पयसः कर्मत्वसिद्ध्यर्थं जन्यत्वम् अपहाय प्रयोज्यत्वं सन्निविष्टम्। दुःधातोः व्यापारद्वयं लभ्यं विभागानुकूलव्यापारानुकूलव्यापारार्थः दुःधातोः। अत्र विभागः पयोनिष्ठः तदनुकूलव्यापारो गोनिष्ठः तदनुकूलव्यापारो गोपनिष्ठः। जन्यत्वनिवेशे तु पयोनिष्ठविभागस्य प्रधानीभूतव्यापारप्रयोज्ये अपि तज्जन्यत्वात् कर्मत्वं न स्यात्। प्रयोज्यत्वं च साक्षात् परम्परा साधारणं। साक्षात् परम्परया जन्यत्वं प्रयुज्यत्वे तमप्रत्ययेन लभ्यते। सूत्रे
कर्मग्रहणस्य किं प्रयोजनम् इति प्रश्नः उत्थापितः दीक्षितेन। अर्थात कर्तुरीप्सिततमं कर्म इति सूत्रात् पूर्वम् अधिसिंस्थासां कर्म इति सूत्रम् अष्टाध्याय्यां वर्तते। अधिसिंस्थासां कर्म इति सूत्रात् कर्मपदानुवृत्ति संभवे कर्तुरीप्सिततमं कर्म इति सूत्रे पुनः कर्मग्रहणं किमर्थम् इति मनसि निधाय कर्म इत्यनुवृत्तौ पुनः कर्मग्रहणम् आधारनिवृत्त्यर्थम् इति सिद्धान्तकौमुद्यां लिखितम् अस्ति। अर्थात फलतावच्छेदक संबंधेन फलाश्रयः यह जत अधिकरणं व्यापारतावच्छेदक संबंधेन व्यापाराश्रयो यः तदधिकरणम् एतद् अन्यतरस्मिन् एव आधारपदं रूढम्। यदि पूर्वस्मात् सूत्रात् कर्मपदस्य अनुवर्तनं भवति तर्हि तत्संबंधस्य आधारपदस्य अपि अनुवृत्तिः स्यात्। यतोहि अधिसिंस्थासां कर्म इति सूत्रं प्रति आधारोधिकरणम् इति सूत्रात् आधारपदस्य अनुवृत्तिः भवति। अतः कर्मपदेन साकम् आधारपदस्यापि अनुवृत्तिः स्यात्। तेन गेहं प्रविशति इत्यादिषु एव आधारस्य कर्मसंज्ञा स्यात्, किन्तु हरिं भजति इत्यत्र कर्मसंज्ञा नैव सिद्ध्यति। अतएव अनाधारे इष्टा कर्मसंज्ञा न स्यात्। अतः कर्तुरीप्सिततमं कर्म इति सूत्रे पुनः कर्मग्रहणं विहितम्। व्याकरणशास्त्रे अनुवृत्तिः अधिकारो वा द्विविधः भवति। यथा शब्दाधिकारः अर्थाधिकारश्च। शब्दाधिकारे अर्थरहितः शब्दः एव अधिकृतः अनुवृत्तो वा भवति, परन्तु अर्थाधिकारे अर्थसहितः शब्दः अधिकृतः अनुवृत्तो वा भवति। प्रकृतसूत्रे अर्थात कर्तुरीप्सिततमं कर्म इति सूत्रे कर्मपदस्य अर्थाधिकार स्वीकारे यं शंका समीचीना भवति, समाधानमपि समीचीनं भवति, किन्तु शब्दाधिकार स्वीकारे तो कर्मपदग्रहणं व्यर्थम् एव। इत्थं कर्तुरीप्सिततमं कर्म इति सूत्रस्य व्याख्यानं सम्पन्नम्। अधुना अस्य सूत्रस्य यत् व्याख्यानं प्रदत्तं तत्र कः सारांशः इत्यस्मिन् विषये तत्र विचारः उपस्थाप्यते अथवा सारांशस्य उपस्थापनं क्रियते। कर्तुरीप्सिततमं कर्म इति संज्ञासूत्रम्। अनेन सूत्रेण कर्मसंज्ञा विधीयते। कर्तुरीप्सिततमं भवति संज्ञे, कर्म भवति संज्ञा। ईप्सित शब्दः यौगिकः अर्थात क्रियापरः, संबंध इच्छा विषयपरः अर्थात संबंधुम इष्यमाणम् इति अर्थः। कर्तुः इत्यत्र कर्तरि षष्ठी, प्रकृत्यर्थ प्रत्ययार्थयोः अभेदान्वयः। कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रयः कर्म इति सूत्रार्थः। ईप्सित पदे वर्तमाने अर्थे क्त प्रत्ययो भवति, परन्तु वर्तमानकालः अत्र अविवक्षितः। तेन कटं कृतवान् कटं करिष्यति इति प्रयोगः सिद्ध्यति। स्तोकं पचति इत्यत्र फलस्यापि व्यपदेशिवत् भावेन स्तोकस्य कर्मत्वं संसाधितम्। सूत्रे कर्मपदग्रहणाभावे मासेषु अश्वं बध्नाति इति वाक्ये
मासेषु इत्यस्य कर्मसंज्ञा स्यात् एवं मासानस्वं बध्नाति इति अनिष्टप्रयोगः स्यात्। ईप्सिततमम् इति पदम् अपहाय कर्तुः उद्देश्यं कर्म इति सूत्रकरणे पयसा ओदनं भुङ्क्ते इति वाक्ये पयसः कर्मसंज्ञा स्यात्। सूत्रे तमपग्रहणस्य प्रयोजनं भवति अग्नेः माणवकं वारयति। तमपग्रहणाभावे माणवकस्य कर्मसंज्ञा न स्यात्। वारिधातुः व्यापारद्वयम् अस्ति, संयोगानुकूल व्यापारः अभावानुकूल व्यापारश्च इति शब्दः।